श्रीमद् भागवतम में वर्णित रुद्र गीत। श्री रुद्र उवाच जितं त आत्मविद्वर्य स्वस्तये स्वस्तिरस्तु मे भवताराधसाराद्धं सर्वस्मा आत्मने नमः। नमः पंकजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे संकर्षणाय सूक्ष्माय दुरन्तायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने नमो नमो निरुद्धाय ऋषिकेशेन्द्रियात्मने नमः परमहंसाय पूर्णाय निभृतात्मने स्वर्गापवर्गद्वाराय नित्यं शुचिषदे नमः। नमो हिरण्यवीर्याय चातुर्होत्राय तन्तवे नम ऊर्ज इषेत्रया पतये यज्ञरेतसे तृप्तिदाय च जीवानां नमः सर्वरसात्मने सर्वसत्त्वात्मदेहाय विशेषाय स्थवीयसे नमस्त्रैलोक्यपालाय सह ओजो बलाय च अर्थलिंगाय नभसे नमोऽनन्तर्बहिरात्मने नमः पुण्याय लोकाय अमुष्मे भूरिवर्चसे प्रवृत्ताय निवृत्ताय पितृदेवाय कर्मणे नमो धर्म विपाकाय मृत्यवे दुःखदाय च नमस्त आशिषामीश मनवे कारणात्मने नमो धर्माय बृहते कृष्णाय कुण्ठमेधसे पुरुषाय पुराणाय सांख्ययोगेश्वराय च शक्तित्रयसमेताय मीढुषे अहङ्कृतात्मने चेत आकुतिरूपाय नमो वाचो विभूतये दर्शनं नो दिदृक्षूणां देहि भागवतार्चितं रूपं प्रियतमं स्वाणां सर्वेन्द्रियगुणाञ्जनम् स्निग्धप्रावृघ्नश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायतचतुर्बाहु सुजातरुचिराननम् पद्मकोशपलाशाक्षं सुन्दरभ्रूसुनासिकं सुद्विजं सुकपोलास्यं समकर्णविभूषणम् प्रीतिप्रहसितापाङ्गम् अलकैरुपशोभितं लसत्पङ्कजकिञ्जलक् दुकुलं मृष्टकुण्डलम् स्फुरत्किरीटवलया हारनूपुरमेखलं शङ्खचक्रगदापद्ममालामणि उत्तमरुद्धिमात् सिंहस्कन्धत्विषो बिभ्रत् सौभगग्रीवकौस्तुभं श्रियानपायिन्या क्षिप्त निकषाश्मोरसोल्लसत् पूररेचक संविघ्न वलिवल्गुदलोदरं प्रतिसङ्गक्रामयद्विश्वं नाभ्यावर्त गभीरया श्यामश्रोण्यधिरोचिष्णु दुकुलस्वर्णमेखलं समचारु अङ्घ्रिजङ्घ उरुनिम्नजानुसुदर्शनम् पदाशरत्पद्मपलाशरोचिषा नखद्युभिर्णोऽन्तरङ्गं विधुन्वता प्रदर्शयस्वीयमपास्तसाध्वसं पदं गुरो मार्गगुरुस्तमोजुषाम्
एतद्रूपम् अनुद्धेयम् आत्मशुद्धिमभीप्सताम् यद्भक्तियोगो भयदः स्वधर्मम् अनुतिष्ठताम् भवान् भक्तिमता लभ्यो दुर्लभं सर्वदेहिनां स्वराज्यस्याप्यभिमत एकान्तेनात्मविद्गति तं दुराराध्यमाराध्य सतामपि दुरापया एकान्तभक्त्या को वाञ्छेत्पादमूलं विना बहिः यत्र निर्दिष्टमरणं कृतान्तो नाभिमन्यते विश्वं विध्वंसयन् शौर्यविस्फूर्जितभ्रुवा क्षणार्धेनापि तुलये न स्वर्ग्यं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषा अथानघाङ्घ्रेस्तव कीर्तितीर्थयोरन्तर्बहिर्स्नानविधूतपाप्मणान् भूतेष्वनुक्रोशसुसत्त्वशीलिनां स्यात्सङ्गमो अनुग्रह एष नस्तव न यस्य चित्तं बहिरर्थविभ्रमं तमो गुहायां न विशुद्धमाविशत् यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विचस्ते ननु तत्र ते गतिम् त्रेदं व्यजते विश्वं विश्वस्मिन्नवभाति यत् तत्त्वं ब्रह्म परं ज्योतिराकाशम् इव विस्तृतम् यो माययेदं पुरुरूपया सृजात् बिभर्ति भूयः क्षपयत्यविक्रियः यद्भेदबुद्धिः सदिवात्मदुःस्थया त्वमात्मतन्त्रं भगवन् प्रतीमहि क्रियाकलापैरिदमेव योगिनः श्रद्धान्वितः साधु यजन्ति सिद्धये भूतेन्द्रियान्तः करणोपलक्षितं वेदे च तन्त्रे च तैव कोविदा त्वमेक आद्यः पुरुषः सुप्तशक्तिर्स्तया रजः सत्त्वतमो विभिद्यते महानहं खं मरुदग्निवार्धरा सूरर्षयो भूतगणा इदं यत् सृष्टं स्वशक्तेदमनुप्रविष्टा चतुर्विधं पुरमात्म अंशकेन अथो विदुस्तं पुरुषं सन्तमन्तर्भुङ्क्ते ऋषिकैर्मधुसारघं यः स एष लोकानतिचण्डवेगो विकर्षसि त्वं खलु कालयान भूतानि भूतैरनुमेयतत्त्वो घनावलिवायुरिवा विषह्य प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसम् त्वमप्रमत्ता सहसाभिपद्यसे शूलेलिहाणो हिरिवाखुमन्तकः कस्त्वत्पदाब्जं विजहाति पण्डितो यस्तेवमाना व्ययमाणकेतना विशङ्कयास्मद्गुरुरर्चति स्मयात् विनोपपत्तिं मनवश्चतुर्दश त्वमसि नो ब्रह्मन् परमात्मन विपश्चितां विश्वं रुद्रभयध्वस्तं कुतश्चित् भयागतिः इदं जपत भद्रं वो विशुद्धा नृपनन्दना स्वधर्मम् अनुतिष्ठन्तो भगवत्
नित्यार्पिताश्रया। तमेव आत्मानमात्मस्थं सर्वभूतेष्वस्थितं पूजयध्वं गृह्णन्तश्च ध्यायन्तश्चासकृद्धरिम्। योगादेशमुपासाद्य धारयन्तो मुनिव्रतः समाहिता धियः सर्वा एतद् अभ्यसतादृतः। इदमाह पुरास्माकं भगवान् विश्वसक्प्रति भगवादीनामात्मजानां सिसृक्षु संसिसृक्षताम्। ते वयं नोदिताः सर्वे प्रजा सर्गे प्रजेश्वरः अनेन ध्वस्ततमसः शिश्कुक्ष्मो विविधा प्रजा। अथेदं नित्यदा युक्तो जपन् वहितः पुमान् अचिराक्षेय आप्नोति वासुदेव परायणः। श्रेयसामिह सर्वेषां ज्ञानं निःश्रेयसं परम् सुखं तरति दुष्पारं ज्ञाननौर्व्यसनार्णवम्। य इमं श्रद्धया युक्तो मद्गीतं भगवत्स्तवम् अधियानो दुराराध्यं हरिम् आराधयत् यसो। विन्द्यते पुरुषो मुष्यात् यद्यत् इष्यति असत्वरम् मद्गीतगीतात् सुप्रीतात् श्रेयसामेकवल्लभात्। इदं यः कल्य उत्थाय प्राञ्जलिश्रद्धयान्वितः शृणुयाश्रावयेन्मर्त्यो मुच्यते कर्मबन्धने। गीतं मयेदं नरदेवनन्दनः परस्य पुंसः परमात्मनः स्तवम् जपन्तेकाग्रधियस्तपो महात् चरध्वमन्ते तत आप्स्यथे स्फितम्।